अथ भवानी भुजङ्गप्रयातस्तोत्रम् षडाधारपङ्केरुहान्तर्विराजत् सुषुम्नान्तरालेति तेजोल्लसन्ति सुधामण्डलं द्रावयन्तीं पिबन्तीं सुधामूर्तिमीडेहमानन्दरूपाम् आनन्दरूपाम् ज्वलत्कोटिबालार्कभासारुणाङ्गीं सुलावण्य शृङ्गारशोभाभिरामा महापद्मकिञ्जल्कमध्ये विराजत् त्रिकोणोल्लसन्तीं भजे श्रीभवानीं कोणत्किङ्किणीनूपुरोद्भासि रत्नप्रभालीढ लाक्षार्द्रपादारविन्दाम् अजेशाच्युताद्यै सुरैः सेव्यमानां महादेवी मन्मोदिते भावयामि सुषोणाम्बराबद्धनीराजन्मारत्न काञ्चीकलापं नितम्बम् पुरद्दक्षिणावर्तनाभिं च तिस्रो वलीरम्यते रोमराजिं भजेऽहं रसद्वत्तमुत्तुङ्गमाणिक्यकुम्भोपमश्रीतनद्वन्द्वमम्बाम्बुजाक्षीं भजे पूर्णदुग्धाभिरामं सवेदं महाहारदीपं सदा प्रस्नुतास्यं शिरीषप्रसुन्नोल्लसद्बाहुदण्डैर्ज्वलद्बाण कोदण्डपाशाङ्कुशैश्च जलत्कङ्कणोद्धारकेयूरभूषा जलब्धिस्फुरन्तीं भजे श्रीभवानीं शरत्पूर्णचन्द्रप्रभापूर्णबिम्बाधरस्मेर वक्रारविन्दस्त्रियं ते सुरत्नावलीं हारताटङ्कशोभां भजे सुप्रसन्नामहं श्रीभवानीं सुनासापुटं पद्मपत्रायताक्षं यजन्तश्रियं दानदक्षं कटाक्षं ललाटोल्लसद्गन्धकस्तूरिभूषां ज्वलद्भिस्फुरन्तीं भजे श्रीभवानीं चलत्कुण्डलां ते भ्रमद्भृङ्गवृन्दां धनस्निग्धदम्मिल्लभूषोज्ज्वलन्तीं स्फुरन्मौलिमाणिक्यमध्येन्दुरेखा विलासोल्लसद्दिव्यमूर्धानमीडे स्फुरत्वम्बबिम्बश्च मे हृत्सरोजे सदा वाङ्मयं सर्वतेजोमयं च इति श्रीभवानी स्वरूपं तवेदं प्रपञ्चात् परं च अतिसूक्ष्मं प्रसन्नं गणेशानिमाद्याखिलैः शक्तिवृन्दैः स्फुरत्श्री महाचक्रराजोल्लसन्तीं परां राजराजेश्वरीं तां भवानीं शिवां कोपरिस्तां शिवां भावयेऽहं त्वमर्कस्त्वमग्निस्त्वमिन्दुस्त्वमापत्वमाकाश भूवायवस्त्वं चिदात्मा यदन्येन कश्चित् प्रकाशोऽस्ति सर्वं सदानन्दसंवित् स्वरूपं तवेदं गुरुस्त्वं शिवस्त्वं च शक्तिस्त्वमेवासि माता पितासि त्वमेवासि विद्या त्वमेवासि बुद्धिः गतिर्मे मतिर्देहि सर्वं त्वमेव श्रुतीनामगम्यं सुवेदागमाध्यैः महिम्नो न जानाति पारं तवेदं स्तुतिं कर्तुमिच्छामि ते त्वं भवानि क्षमस्वेदमम्ब प्रमुग्धः किलाहं शरण्ये वरेण्ये सुकारुण्यपूर्णे हिरण्योदरैर्हृदये
भक्तिरगम्येति पुण्ये भवारण्यभीतं च मां पाहि भद्रे नमस्ते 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 भवानी नमस्ते भवानी फलश्रुति इमामन्वहं श्रीभवानी भुजङ्ग स्तुतिं यः पठेत् श्रोतुमिच्छेत् तस्मै स्वकीयं परं शाश्वतं चैव सारं श्रियं चाष्टसिद्धिं च देवी ददाति भवानी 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 त्रिवारमुदारं मुदा सर्वदा ते जपन्ति च शोकं न मोहं न पापं न भीति कदाचित् कथञ्चित् कुतश्च जानानाम् इतीमशङ्कराचार्यविरचितं भवानी भुजङ्गप्रयातस्तोत्रं सम्पूर्णम्।